इस कार्यक्रम के पुण्यार्चक हैं श्री 1008 श्री दिगंबर जैन ज्ञानोदय महाअतिशयकारी तीर्थ क्षेत्र नारेली, अजमेर, राजस्थान। नारेली में भी ऑनलाइन शांत धर्म, नारेली का तो नारेली। नारेली के भगवान ही, वो तो एक चीज ऐसी है कि ऑनलाइन तो क्या, उसका तो मन से भी ध्यान करोगे तो भी तुम्हारा बेड़ा पार है। ज्ञानोदय तीर्थ में स्थित जो मनुष्य नाथ भगवान है, उनका तो शक्ति ऐसी है, विश्व की पहले सबसे बड़ी एनर्जी, सबसे बड़ी ताकत उसमें है। उसका तो स्वयं शांति धारा करता है तो धन्य है, यदि वो ऑनलाइन भेज के करवाता है तो भी उतनी भागीदार है, और यदि मन से भी ध्यान करता है तो भी उस मूर्ति की इतनी शक्ति है कि मन से ध्यान करने के लिए वह मूर्ति उस भक्तांबर के श्लोक को सत करती है कि हे भगवान तत्संग कथापि जगताम दुरतानि अंतिम। आपका स्मरण तो ठीक रहा, आपका नाम और आपका कथा का स्मरण करते ही पापों का क्षय हो जाता है। ऐसी वो ज्ञानोदय स्थित मुनि सुब्रतनाथ भगवान की है। अभी उसका भी प्रश्न आया था कि वहां की मूर्ति में आज भी लोग ऑनलाइन कर रहे हैं। मिश्री बाबू ने विकास के पास समाचार भेजा कि ऐसी आज भी इस स्थिति में, ऐसे लॉकडाउन के अंदर एक दिन भी ऐसा नहीं गया जब वहां पर शांति धारा मुनि सुब्रतनाथ के लोग नहीं कर रहे हो। जब मैंने कहा क्यों नहीं करेंगे, वो मूर्ति ही ऐसी विपदाओं के लिए तो है। तभी तो मैंने उस मूर्ति को जब मिला था तो सारे भारत से कहा था एक अलौकिक शक्ति मिली है जो सारे भारत के लिए एक संजीवनी बूटी का काम कर। श्रीमन्नितामरिशिरष्टरत्नदीप्ति तुया विवासि चरणाम्बुजयोग्नमीशम् अर्हन्तमुन्नतपद प्रभमाभिनम तन्मूर्तिशुद्धविषेकविधिं करेशे। अत पूर्ण दीपनन पूर्वचन सकल भाव पूजा मन सब श्री पंच गुरु भक्ति पुरुषम कारुसर्गम करोमि। या कित्तिमास्तदितरापितिमाजिनस्य संस्थापयन्ति पुरुहूति मुखादयस्ता सद्भावे लब्धि समयादिनिमित्तयोगा तत्तैव मोज्जलिधियां कुसुमं क्षिपामि दिव्यपुष्पाञ्जलिं क्षिपामि। श्रीकल विशदाक्षितो गै श्रीप्रस्तरे पोडि शशाङ्गिकल्पै श्रीवर्तिके चान्दिमसीर्तिवार्ता सत्यापयन्ते श्रियमां लिखामि। ॐ यरं श्रीकालेखनं करोमि। कनकादिनिभं क्रमं पावनं पुण्यकारुणं स्थापयामि परं पीठे जिनस्वनाय भक्तिदा। ॐ ऋषिपीठस्थापनं करोमि। अमरि सुदर पीठ कुंभ तलद्जातप निवारक भूषिताक वरदसुनन्द जय पाटे पदावली सिंहासने जिने भवन्ति महंसयामि। विश्वादिषु वीरान्ता जन्मप्त जिष्णु चर्चितान् स्थापयामि श्रीकाये भक्तापीठे महोत्सवो। ॐ श्री धर्मतीर्थादिनाथ भगवान पांडुक्षला पीठे सिंहासने तिष्ठ तिष्ठ तिष्ठ। सभी लोग नमोस्तु करेंगे बैठकर। हे भगवान नमोस्तु नमोस्तु नमोस्तु। श्री तीर्थ कृष्ण पनिवर्धि विदौ सुरेन्द्र क्षीराब्धिवारिणीरपूर्वयदोद्यकोम्बा तस्तां दिशानि विविभावियथाह्य संस्थापये कुसुम चंदन भूषिताके सात कुंभे कुंभोगान क्षीराब्धिस्ते पुरतान स्थापयामि जिनस्नाने चंदनादि सुचर्चितान। ओम श्री चतुर्कुल चतुर्गल स्थापनं करोमि। अर्घ्य ले आनंद निर्वर सुर प्रमदादिगाने मादित्यपुर जय शब्द कलप सस्ते उद्गीयमानि जगि। कीर्ति पति कीर्ति मेना पितस्थलें वसुविदा चनयोल्लसामि। ॐ स्मिनाय पीठाय जिनाय अर्घं दर्पामिति स्वाहा। क्रीडैरपि हीनितप्ता ज्ञात्वापि भक्तिवसितः परमादिदेवं त्वं स्वीय कल्मषि गणोन्मतिनाय देव सुदुददैरविनयामि महाभिषेकम्। अभिषेक करेंगे। ॐ ह्रीं श्रीं क्लीं ऐं अर्हं बं मं हं सं तं पं बं बं मं मं हं हं सं सं तं तं पं पं झं झं झिविं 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 द्रां द्रां द्रीं द्रीं द्रव द्रव नवते भगवते श्रीमते पवित्र जनश्यामते स्वाहा। तीर्थोत्तम वैनिरक्षीरवादिरूपके स्नापयामि जन्मातान् सर्वादिसिद्धिदान्। ॐ नृस्य विश्वादि वीरान्तान् जले स्वाहा। ॐ ऋषि विश्वादि वीरान्तान् जले निष्माप्यामिति स्वाहा। ॐ ऋषि विश्वादि वीरान्तान् जले निष्माप्यामिति स्वाहा। ॐ ऋषि विश्वादि वीरान्तान् जले निष्माप्यामिति स्वाहा। सकल भुवननाथं तं जिनेन्द्रं सुरेन्द्रे लवसिद्धमात्मं स्नापकं स्नापयामः। यद्बन्धवारा बिन्दिरोकोपनिमणा प्रभृति विभातुं भुक्तिसन्भुक्ति लक्ष्मी। ॐ ऋषि विश्वादि वीरान्तान् जले निष्माप्यामिति स्वाहा। ॐ ऋषि विश्वादि वीरान्तान् जले निष्माप्यामिति स्वाहा। ॐ ऋषि विश्वादि वीरान्तान् जले निष्माप्यामिति स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं अर्हं बं मं हं सं तं पं बं बं मं मं हं हं सं सं तं तं पं पं झं झं झिं झिं छिं छिं द्रां द्रां द्रीं द्रीं द्राव द्राव नमोते भगवते श्रीमते। ॐ ह्रीं क्रों मं पापं खण्डय खण्डय जय जय दय दय पच पच पाचय पाचय। ॐ नमरं झं झिविं छिविं हं सं झं बं यः सा छां छीं छौ छे छौं छं छा छिविं ह्रां ह्रीं ह्रौ ह्रे ह्रौ ह्रा द्रां द्रीं द्राव द्राव नमवते भगवते श्रीमते। ठाठा अस्माकं परम पूज्य संत शिरोमणि आचार्य भगवान विद्या सुंदर सासंग आरोग्यतम निर्यापक मुनि श्री समय सागर जी मुनि श्री योग सागर जी मुनि श्री नियम सागर जी ज्ञानोदय क्षेत्र प्रेता मुनि पुंगव श्री सुधा संग सासंग आरोग्यतम जितने भारतवर्ष मुनि आर्य संघ समस्त आरोग्यतम श्रीरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शांतिरस्तु कांतिरस्तु कल्याणमस्तु स्वाहा। एवं अस्माकं कार्य सिद्धार्थं सर्वविघ्नार्थं श्रीमद् अरहत सर्व परमेष्टि परम पवित्राय नमो नमः। अस्माकं समस्त शांति धाराकर्ता श्री शांति भट्टारक पाद पद्प्रसाद सद्धर्म शिवला ऐश्वर्यवृद्धिरस्तु सद्धर्म सौस्य स्पर्श स्वर्ग प्रसुदन्तु नः। ओम विश्वाद्या श्री वर्धमान पंच चतुर्विंशति अर्हंतो भगवंता सर्वज्ञ परम मंगल अस्माकं श्रावक सृष्टि शांति रजनी श्रीमती निर्मल जैन सुकमाल चंद जैन अमित कुमार जैन स्वस्थ लावितु तारा जैन समस्त परिवार कृतिका जैन लवेश जैन बगड़िया अपूर्व इंद्रा नरेंद्र मोरावत इंदौर समस्त परिवार विधि जैन गौरव जैन आयंस जैन सालगिया समस्त परिवार श्री रामजी लाल पारसमल जैन मंजुलता जैन सुमित प्रकाश जैन रेणु जैन डॉक्टर अंकित जैन डॉक्टर ईशिता जैन अर्पित जैन दर्शन जैन कनिष्का जैन जयपुर समस्त परिवार श्रीमती प्रेमवती जैन शैलेश कुमार जैन गीता जैन अनुज जैन नेहा जैन ईशु जैन काजल जैन प्रदीप जैन धर्मेंद्र जैन सुशीला कुमारी अजय जैन कुल नायक परिवार अजमेर समस्त परिवार सुधीर जैन राजीव जैन सौरभ जैन देवांश जैन प्रमला जैन विभा जैन सारिका जैन देवांश जैन दिलवारी अजमेर समस्त परिवार से सौरभ जैन समस्त परिवार लालचंद जैन लालचंद जैन श्रीमती पुष्पा देवी विजय कुमार जैन शकुंतला जैन अजय जैन श्रीमती सुरेखा जैन संजय जैन प्रीति जैन सौरभ जैन सिद्धार्थ जैन तान्या जैन बिट्टू डॉक्टर दीपांशी जैन पूनम जैन समस्त लोहारिया परिवार धौलपुर समस्त परिवार पदमचंद ललित कुमार जैन समस्त परिवार से भोपाल निवासी समस्त ज्ञानचंद जैन दर्शन रजनी जैन दृष्टि जैन अलख जैन अरहंत जैन स्वाति जैन शोभित जैन सर्वज्ञ जैन कानपुर समस्त परिवार से जिनेन्द्र कुमार जैन प्रेमलता जैन रश्मि जैन प्रहलाद जैन ऋषभ आशीष जैन मेरठ समस्त परिवार से दिनेश कुमार जैन गुणमाला रजत ऋषभ मानसी ओनरिया परिवार पिथवा जैन चिक्कू जैन आगरा समस्त परिवार से श्रीमती मीरा जैन अजय कुमार जैन अंजलि जैन। नितेंद्र जैन, नीतू जैन, विनीत जैन, रूबी जैन, श्रद्धा जैन, खुशी जैन, मन्नत जैन, तन्वी जैन, गर्भ जैन, काव्या जैन, समस्त साहुला परिवार अजमेर समस्त परिवार से समस्त शांति धारा करता, समस्त परिवार से समस्त तीर्थरक्षक, समस्त गौरक्षक, समस्त विधान करता, समस्त परिवार से यहमित्तम च सिद्धिं तन्वन्तु सद्धर्म कायुषि यहमित्तम च सिद्धिं प्रक्षन्तु नः। ओम नमोहते भगवते श्रीमते श्री पारिस्थितंकराय श्री रत्नात्तरूपाय दिव्य तेजमूर्ति प्रभा मंडल मंडिताय द्वादश गण अनंत चतुष्टय सहिताय समूषण केवल ज्ञान लक्ष्य सुताय अष्टादश षट्चात्र सुगस्ताय परमिष्टिपत्र सम्यक ज्ञान स्वयं सिद्धाय बुद्धाय परमात्मनि परम सुखाय त्रिलोकमयिता अनंत संसार चुकना अनंत दर्शना वीर सुखाय त्रिलोक वसंकराय सत्य ज्ञान सत्य बड़ा मंडल मंडिताय ऋषियारिका श्रावक श्राविका प्रमुख चतुस्संगोत्सव विनाशनाय घाती कर्म छंकराय अजराय अवय अस्माकं श्रावक सृष्टि प्रतिदिन के शांतिधार करता सृष्टि श्रीमान सुभाष जी, सरोज, रेणु, अंजलि, आरती, आरव, कमल, कमल सतीदेवा, आदित्य वर्धमान, सोनीपत समस्त परिवार से समस्त श्रावक श्राविका उपस्थित सकल दिगंबर जैन समाज भारत वर्षणा व्याधिं घिनंतो व्याधिं घिनंतो व्याधिं घिनंतो। श्री जिनाभिषेकम पूजन सदा अस्माकं समस्त शांतिधारा कर्ता सेवकानां सर्वदोष रोग शोक भय पीड़ा विनाशनां भवतु। ओम नमोते भगवते पेक्षिणा श्री दुष्कर्मसा दिव्य तेजमूर्ति नमः। श्री शांतिनाथाय शांतिकराय सर्वगुणाशनाय सर्वगुणाशनाय सर्वगुणचितनाशनाय सर्वारिष्ट शांतिकराय ओम ह्रां ह्रीं अस्याउ नमः। मम सर्वविघ्न शांतिं कुरु कुरु, मम सर्वतुष्टिं कुरु कुरु, मम सर्वपुष्टिं कुरु कुरु स्वाहा। मम कामां रति कामां बलि कामां क्रोधं पापं वैरं च अग्निवायु भयां सर्वशत्रु विघ्नां सर्वोपसर्गां सर्वविघ्न भयां सर्वराज भयां सर्वचौर दुष्ट भयां सर्वसाधि सिंहादि भयां सर्वग्रह भयां सर्वदोष व्याधिनां च सर्वपरमन्त्रां सर्व आत्मघातं परघातं च सर्वसूरोगं कुक्षिरोगं अच्छिरोगं शरीरोगं जरोगं च सर्वनर्मारीं सर्वजस्गोस्मेस्मारीं सर्वसस्धान वृक्ष लता गुल पत्र पुष्प फल मारीं सर्वराष्ट्रमारीं सर्वकुल डाकनी भयानी सर्ववेदनीयां सर्वमोहिनीयां सर्वस्मारीं अस्माकं श्रीमती निर्मल जैन, सुकुमाल चंद जैन, अमित जैन स्वस्थ लाभितु तारा समस्त परिवार कृतिका जैन, लवेश जैन, बगड़िया, अपूर्व जैन, इंदिरा जैन, नरेंद्र कुमार मुराबत, इंदौर समस्त परिवार से विधि जैन, गौरव जैन, आयंस जैन, सालगिया समस्त परिवार से श्री राम जी लाल, पारसमल जी, मंजुलता जैन, सुमित प्रकाश जैन, रेणु जैन, डॉक्टर अंकित जैन, डॉक्टर ईशिता जैन, अर्पित जैन, दर्शन जैन, कनिका जैन, जयपुर समस्त परिवार से समस्त शांति धारा करता सकल दिगंबर जैन समाज भारत वर्षा तीर्थ रक्षक में गौरक्षक में शांति धारा ज्योति जैन, मुकेश जैन, पटौदी, इंदौर समस्त परिवार से अशुभ खानी अशुभ खानी अशुभ खानी दुष्ट जन कितान मंत्र तंत्र दृष्टि मिष्टि छेदोषान सर्व दुष्ट देव दानव वीर नर नाहर कृतोषान सर्वाष्ट कुल नाग जनित विस्मयानी सर्व स्थावर जंगम सर्वादि कृतोषान सर्व सिंहाष्ट पदादि कृतोषान पर शत्रु कितमर्जुन विदेशनम मोहन वशीकरणादि कृतोषान ओम अस्मभ्यं ज्ञानोदय चेत नारिली समस्त कार्य निर्विघ्न संपन्नार्थम चक्र विक्रम सत्य तेजो बल सौर वीर शांतिम पूरा पूरा सर्व जीवानंदना सर्व जनंदना सर्व भव्यानंदना सर्व गोकुलंद च सर्व राजानंदना सर्व ग्राम नगर कीट करवट मंटम पट्टम दो संभानंदना सर्वानंदनम कुरु कुरु स्वाहा। इस सुखम तिकले किसु व्याधि विसन वर्जितम अभ्यम मह यत् सुखम तिकले व्याधि वितम वर्जितम अभ्यम षष्टिरस्तु विदिति श्री शांतिरस्तु सिंहस्तु जयस्तु नित्य माग्रस्तु। श्रावक सृष्टि श्रीमान सुभाष जी, सरोज, रेणु, अंजलि, आरती, आरव, कुमाम, कमल, सचदेवा, सोनीपत समस्त परिवार से श्रीमती प्रेमवती जैन, शैलेश कुमार जैन, गीता जैन, अनुज जैन, नेहा जैन, ईसु जैन, प्रदीप जैन, धर्मेंद्र, सुशील, अजय कोला नायक परिवार अजमेर समस्त परिवार से नरेंद्र कुमार जैन, राजकुमार जैन, श्यान जैन, शिल्पा जैन, अंकुश जैन, अंजलि जैन, सानवी जैन, प्रदीप जैन, नीलम जैन, प्रतिभा जैन, निमेश, पंकज, सीमा, पुनीत, अलका, कृति, पीनल, संयम, टियांसी, सौम्या, काव्यांश, मियांश समस्त सोनी परिवार चांदखड़ी समस्त परिवार से योगेश चंद जैन स्वस्थ लाभितु, सुरेश चंद जैन स्वस्थ लाभितु, श्रीमती बनमाला जैन, भूपेंद्र जैन, मनीष जैन, मनीषा जैन, शिल्पी जैन, गर्भित जैन, दिव्यांश जैन, मोहन जैन, लव्यान जैन समस्त परिवार पांड्या परिवार अजमेर समस्त परिवार से समस्त शांति धरकर्ता सकल दिगंबर जैन समाज भारत वर्षणा जिनका आज जन्मदिन हो, कोई भी मांगलिक कार्यक्रम उन समस्त परिवार के लिए मंगल भावना समस्त परिवार स्वस्थ रहे मंगल भावना माते हैं। तुष्टिरस्तु पुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु दीर्घरस्तु धनानि सदा सन्तु सद्धर्म सेवा बुद्धिरस्तु। ओम ह्रीं श्रीं क्लीं एवं नमः श्याउ स अनहद नमो धर्म सरशांतिं कुरु कुरु स्वाहा। ओम। ॐ ह्रीं श्रीं क्लीं रस्यौस अनाहत नमो हृदय शान्तिं कुरु कुरु स्वाहा। ॐ ह्रीं श्रीं क्लीं रस्यौस अनाहत नमो हृदय शान्तिं कुरु कुरु स्वाहा। आयुर्वल्लिविलासं सकल सुकृतनुत्तासनल्पं धीरं वीरं शरीरं निरूपं तनुचित्तित कीर्तिं सिद्धिं वृद्धिं समेतं प्रत्युत्तुच्चैः प्रतापं कान्तिं शान्तिं समाधिं वित्तरक्तयुक्तममत्मा शान्तिधारा सम्पूजिकानां पित्पालिकानां यतीन्दिसामनि तपोधनानां दिशष्टिरष्टसि पुरसिरज्ञ करोतु शान्ति भगवान् जिनेन्द्र करोतु शान्ति भगवान् जिनेन्द्र करोतु शान्ति भगवान् जिनेन्द्र। विभाति ससाङ्गिकान्त मुचेस्ततं स्थिगिति भानुकर प्रतापं मुक्ताफलपिकरिजालि विबद्य विख्यापयति जगितः परमेश्वरतं। ॐ यष्टिप्रातिमते छतते स्थापयामि। चमन चमन ले लो। कुन्दावताति चलि चामरु चारु सुवा विभ्याजते तविव पूकलिदोति कान्त उच्चैः साङ्गि शुचि निर्जय बारिदार मुचेष्टतं सुरगिरेर्विसाति कुम्भ। ॐ यष्टिप्रातिमति चमर्दे स्थापयामि। अर्घ्य ले लो। पानीय चंदन सदक्षत पुष्प पुंजय नैवेद्य दीपक स्वरूप फल प्रजेन कर्मष्टकं कृतन वीर मनंत शक्ति संपूजयामि महिषां महिषां निदान। ॐ अभिषेकान्ते विश्वादिमितमर्गं दर्पां ते स्वाहा। पुष्पलले हे तीर्थे पानि जियशोधविलिखिदासा सिद्धोक्षिदाक्षि भवेदो के महागदान सद्भाव्यः जनति पङ्किकवन्दिकल्पा इयं जिना सतति शान्तिकरा भवन्तु। ॐ अभिषेकान्ते सतत पुष्पाञ्जलिं क्षिपामि। नारेली में भी ऑनलाइन शांत धर्म नारेली का तो नारेली के भगवान का भगवान ही वो तो एक चीज ऐसी है कि ऑनलाइन तो क्या उसका तो मन से भी ध्यान करोगे तो भी तुम्हारा बेड़ा पार है। ज्ञानोदय तीर्थ में स्थित जो मनुष्य नाथ भगवान है उनका तो शक्ति ऐसी है, विश्व की पहले सबसे बड़ी एनर्जी सबसे बड़ी ताकत उसमें है। उसका तो स्वयं शांति धारा करता तो धन्य है, यदि वो ऑनलाइन भेज के करवाता है तो भी उतनी भागीदार है, और यदि मन से भी ध्यान करता है तो भी उस मूर्ति की इतनी शक्ति है कि मन से ध्यान करने के लिए वह मूर्ति उस भक्तांबर के श्लोक को सत करती है कि हे भगवान तत्संग कथापि जगताम दुरतानि अंतिम। आपका स्मरण तो ठीक रहा, आपका नाम और आपका कथा का स्मरण करते ही पापों का क्षय हो जाता है। ऐसी वो ज्ञानोदय स्थित मुनि सुब्रतनाथ भगवान की है। अभी उसका भी प्रश्न आया था कि वहां की मूर्ति में आज भी लोग ऑनलाइन कर रहे हैं। मिश्री बाबू ने विकास के पास समाचार भेजा कि ऐसी आज भी इस स्थिति में ऐसे लॉकडाउन के अंदर एक दिन भी ऐसा नहीं गया जब वहां पर शांति धारा मुनि सुब्रतनाथ के लोग नहीं कर रहे हो। जब मैंने कहा क्यों नहीं करेंगे, वो मूर्ति ही ऐसी विपदाओं के लिए तो है। तभी तो मैंने उस मूर्ति को जब मिला था तो सारे भारत से कहा था एक अलौकिक शक्ति मिली है जो सारे भारत के लिए एक संजीवनी बूटी का काम करती। इस कार्यक्रम के पुण्यार्चक थे श्री 1008 श्री दिगंबर जैन ज्ञानोदय महाअतिशयकारी तीर्थ क्षेत्र नारेली अजमेर राजस्थान। इस कार्यक्रम के पुण्यार्चक हैं।